प्रणमामि महोदयाः। नमो नमः महोदय। नमः। रामाचल जी बिहारे जी गुरुदेव। विज्ञापनम् आगतमस्ति अद्य दृष्टवान्। करोतु भवान्। पूरयामि भवतः आशीर्वचनस्य। भवतु। नमामि आचार्यः। नमः। जनाः विलम्बेन आगच्छन्ति। सर्वे चिन्तयन्ति यत् मङ्गलाचरणानन्तरमेव भवतु। आरम्भं करोतु। आं महोदय, प्रारम्भं करोमि। दर्शनशास्त्रस्य अस्मिन् साङ्ख्यकारिका तत्त्वविवेचनवर्गे भवतां सर्वेषां संस्कृतानुरागिणां विद्वज्जनानां गुरूणां च स्वागतं। सर्वेभ्यश्च नमः। इदानीम् अस्य साङ्ख्यकारिका तत्त्वविवेचनवर्गस्य आरम्भे अहम् अद्यतनं मङ्गलाचरणं कर्तुं श्रीमतः राम अचल महोदयान् सादरं प्रार्थयामि। एते महोदयाः सम्प्रति देवगृहजनपदे मधुपुरे +2 शिक्षकरूपेण संस्कृतशिक्षकरूपेण कार्यं कुर्वन्तः सन्ति। पुनश्च संस्कृतभारत्यां देवगृहजनपदस्य सहसंयोजकाः अपि एते सन्ति। इदानीम् अहं मङ्गलाचरणार्थं महोदयान् निवेदयामि। श्रीमन्तः रामचल महोदय। धन्यवादः। धन्यवादः। यं वैदिका मन्त्रदिशः पुराणा इन्द्रं यमं मातरिश्वानमाहु वेदान्तिनो निर्वचनीयमेकम् यं ब्रह्म शब्देन विनिर्दिशन्ति शैवायमीशं शिवयेत्योजं यं वैष्णवा विष्णुरित्यस्तुवन्ति बुद्धस्तथाहरन्निति बौद्धजैना सत्त्रियकालेति चाशीकसन्ता शास्तेति केचित् प्रकृतिः कुमारा स्वामीति मातेति पितेत भक्त्या यं प्रार्थयन्ते जगदीशतारं स एक एव प्रभुरादुतीया स एक एव प्रभुरादुतीया। धन्यवादः। आं धन्यवादाः महोदयाः। इदानीम् अस्य साङ्ख्यकारिका तत्त्वविवेचनवर्गस्य
आरम्भे अद्यतन व्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं प्रार्थयामि। श्रीमन्तः आचार्याः। शोभनम। परन्तु प्रायः जनाः अत्र धर्मकारणात् अशुद्धिं कुर्वन्ति। बुद्धस्तथार्हन् इति तत् बौद्धजैन अर्हन् इति शब्दः अस्ति। बुद्धस्तथार्हन् इति। तर्हि वस्तुतः अस्ति किं र इत्यस्य पूर्वम् उच्चारणं भवेत्। अहं एतस्मिन् विषये शिक्षयामि यत् रेफ् यः अस्ति र यः अस्ति अर्थात् स्वरविहीनः र वर्णः सः द्विविधः। यदि पूर्वम् आगच्छति तर्हि अग्रिमस्य वर्णस्य शिरसि विराजते। यथा कर्म तथैव अर्हन्। पुनः अहं कथयामि यत् यदि सः रेफ वर्णः यदि कस्यापि वर्णस्य पश्चात् आगच्छति तर्हि तस्य पादस्पर्शं करोति। यथा क्रम क अनन्तरं र अस्ति, अतएव क्रम अधः आगतः। उच्चारणे यद् कदापि लेखने तु बहुशः जनाः संस्कृतज्ञाः न कुर्वन्ति, परन्तु समाजे वयं तु पश्यामः एव। यथा आशीर्वाद इत्यस्य लेखने प्रायः शुद्धिः दृश्यते। तर्हि आशीर्वाद वा इत्यस्य पूर्वं र अस्ति, अतएव वा इत्यत्र उपरि रेफ रूपेण भवेत् आशीर्वाद। तथैव अर्हन्। तर्हि र पूर्वमस्ति ह तदनन्तरम् अर्न् इत्थम् अनेके कथयन्ति। उच्चारणे अत्र दोषः भवति इति। तर्हि सः परिहारयोग्यः अस्ति। अस्तु, प्रबोधनार्थं धन्यवादः महोदय। उत्तममस्ति। जानाति, परन्तु भवति इत्थं जायते। अस्तु, तर्हि 38 कारिका अस्ति। तन्मात्राण्य विशेषास्तेभ्यो भूतानि पंच पंचभ्यः एते स्मृता विशेषाः शान्ता गोदाश्च मूढाश्च। तन्मात्राणि अविशेषाः। अत्र तन्मात्राणि अविशेषाः सन्ति इति उक्तमस्ति। तेभ्यः भूतानि पंच पंचभ्यः। तेभ्यः अर्थात तन्मात्रेभ्यः पंच महाभूतानि जायन्ते। पंचभ्यः पंच अर्थात एकैकशः एकस्य एकस्य उत्पत्तिः जायते। अतएव पंचभ्यः पंचभूतानि। एते स्मृता विशेषाः। कथं एते विशेषाः सन्ति? स्थूलभूतानि विशेषाः कथं सन्ति? यतोहि एते विशिष्ट गुणयुक्ताः सन्ति। ते विशिष्टा गुणाः के सन्ति? शान्ता गोदा मूढाश्च। पुनः पश्यामः।
मात्राणि अविशेषाः। तर्हि सूक्ष्म भूतानि तन्मात्राणि, स्थूल भूतानि महाभूतानि। तर्हि स्थूल भूतानि महाभूतानि यानि सन्ति तानि विशेष गुणयुक्तानि सन्ति। सूक्ष्म भूतानि तन्मात्राणि यानि सन्ति तानि विशेष गुणयुक्तानि न सन्ति, अतएव अविशेषः। तर्हि अविशेषेभ्यः कथम अविशेषः? यतोहि शान्तादि गुणाः तत्र न विराजन्ते। शान्तादि गुणाः स्थूल भूतेषु अर्थात महाभूतेषु विराजन्ते। अतएव एते सन्ति विशेषा, सूक्ष्म भूतानि च सन्ति अविशेषा। तर्हि अत्र अस्ति तन्मात्राणि अविशेषा, अर्थात सूक्ष्म भूतानि अविशेषा सन्ति। तेभ्यः पंचभ्यः पंचभूतानि जायन्ते। पंच सूक्ष्म भूतानि अथवा तन्मात्राणि कानि कानि सन्ति वयं जानीमः। शब्द स्पर्श रूप रस गंध इति रूपेण। तर्हि शब्द स्पर्श रूप रस गंधा ये सन्ति एते सर्वे तन्मात्राणि सन्ति। तन्मात्रा तत्मात्रा अर्थात एतेषां स्वरूपस्य दर्शनं न भवति। स्वरूपतः एतेषां दर्शनं वयं न कुर्मः, परन्तु तेषाम् अनुभवः तु भवत्येव। एतैः तन्मात्राभिः पंच महाभूतानि क्रमशः जायन्ते। अर्थात शब्दतः आकाशस्य उत्पत्ति, स्पर्शतः वायोः उत्पत्ति, रूपतः अग्नेः उत्पत्ति, रसतः जलस्य उत्पत्ति, पुनश्च गंधतः पृथिव्याः उत्पत्ति। अर्थात एषु एषु महाभूतेषु एते एते विषयाः भवन्ति। एतानि तत्त्वानि एते गुणाः तत्र भवन्ति। अर्थात आकाशे शब्दः भवति, वायौ स्पर्शः भवति, अग्नौ रूपं भवति, जले रसः भवति, पृथिव्यां च गन्धः भवति। इत्थम् एतेषां पंच महाभूतानां विवरणं जायते। परन्तु शब्द स्पर्श रूप रस गन्धाः ये सन्ति ते तन्मात्रा रूपेण सन्ति, अतएव सूक्ष्म भूतानि सन्ति। परन्तु तेषां ज्ञानं भवति। कथं ज्ञानं भवति? तेषां ये पंच महाभूतानि सन्ति तैः तेषां ज्ञानं जायते। अर्थात आकाशेन शब्दस्य, वायोः स्पर्शस्य, अग्निद्वारा रूपस्य, जलेन रसस्य, पृथिव्या च गन्धस्य। पृथ्वी शब्दः यः अस्ति सः प्रायः लौकिक संस्कृते तु पृथ्वी एव लिख्यते, थव संयुक्त अस्ति, परन्तु पृथिवी इति शब्दः अपि अस्ति। सः अपि शब्दः शुद्धः अस्ति। वैदिक वेदेषु पृथिवी शब्दः एव अधिकतया मिलति। पृथिवी थः ह्रस्वइकारः वदिकारः। तर्हि तत्र गन्धवती पृथ्वी वैशेषिक दर्शने उक्तमस्ति यत् गन्धवती पृथ्वी भवति। एतेषां सर्वेषां विवेचनं वैशेषिक दर्शने विशेष रूपेण कृतमस्ति। तत्र
एतेषां गुणानां विवेचनं तत्र अस्ति। तर्हि सांख्यकारिकायाम् एतेषां विवेचनक्रमे उक्तमस्ति यत् एतानि पञ्चमहाभूतानि एतेभ्यः पञ्चतन्मात्रेभ्यः भवन्ति। एते स्मृताः विशेषाः। अतएव महाभूतानि यानि सन्ति ते विशेषाः सन्ति। कथं विशेषाः सन्ति? यतोहि विशिष्टगुणयुक्ताः सन्ति। ते विशिष्टगुणाः के सन्ति? तत्र अस्ति शान्तः, शान्ताः, घोराः, मूढाश्च। वस्तुतः शान्ताः, घोराः, मूढाः इत्यस्य अभिप्रायः अस्ति सत्त्वगुणयुक्ताः, रजोगुणयुक्ताः, तमोगुणयुक्ताश्च। अतएव शान्तः भावः यः अस्ति सः कस्य? सत्त्वगुणस्य। अतएव शान्तः अर्थात् सत्त्वगुणयुक्ताः। घोराः येन दुःखं जायते तर्हि रजोगुणेनैव दुःखस्य प्रतीतिः भवति। अतएव घोराः अर्थात् रजोगुणयुक्ताः। मूढाः अर्थात् तमोगुणयुक्ताः। इत्थम् एते विशेषाः सन्ति। सूक्ष्मभूतानि च अविशेषाः सन्ति। सूक्ष्मभूतानां ज्ञानं कथं भवति? पंचमहाभूतेभ्यः तेषां ज्ञानं भवति। यत् एतानि तत्त्वानि सन्ति तेषु तत्त्वेषु किमपि वैशिष्ट्यं तु स्यात्। तर्हि आकाशे शब्दवैशिष्ट्यमस्ति, वायौ स्पर्शवैशिष्ट्यमस्ति। वायोः विना स्पर्शः न भवति। अग्नौ रूपवत्ता भवति, जले रसवत्ता भवति, पृथिव्यां च गन्धवत्ता भवति। इत्थम् एते पंचमहाभूतानि एतानि सन्ति विशेषाः। अग्रे भवामः। सूक्ष्मा माता पितृजाः सह प्रभूतैस्त्रिधा विशेषाः स्युः। सूक्ष्मास्तेषां नियताः माता पितृजाः निवर्तन्ते। सूक्ष्माः अर्थात् सूक्ष्मतन्मात्राः माता पितृजाः सह प्रभूतैः त्रिधा विशेषाः स्युः। माता पितृजाः सह पितरौ एव शरीरस्य उत्पादकौ स्तः। तर्हि तयोः सहैव प्रभूतै एतानि पंचमहाभूतानि जायन्ते। तावत् पर्यन्तम् एते विराजन्ते। अतएव पंचमहाभूतानि यानि सन्ति तानि जीवन पर्यन्तं विराजन्ते। यावत् पर्यन्तं जीवनं भवति तावत् पर्यन्तं मातृपितृभ्यां प्रदत्तम् अस्माकं यत् शरीरं भवति तत् शरीरं विराजते। यावत् पर्यन्तं तत् शरीरं विराजते तावत् पर्यन्तमेव पंचमहाभूतानि विराजन्ते। तदनन्तरं तेषां क्रमशः नाशः जायते। तत्र त्रिधा विशेषाः उपरि उक्तमस्ति शान्ताः, घोराः, मूढाश्च। पुनः अग्रे अस्ति सूक्ष्मास्तेषां नियताः मातृपितृजाः निवर्तन्ते। सूक्ष्माः तेषां नियताः। सूक्ष्मभूतानि अर्थात् तन्मात्राणि तेषां नियतानि सन्ति। नियतानि सन्ति, निश्चितानि सन्ति। पुनश्च माता पितृजा निवर्तन्ते। मात्रा
च उत्पन्ना, पितृजा जा, पितृ ज अर्थात उत्पन्न, मातृपितृभ्याम येषाम उत्पत्ति भवति ते मातृपितृजा, माता पितृजा अर्थात शरीरम, तर्हि शरीरम तु तावत् निवर्तन्ते, तर्हि शरीरे यानि स्थूलभूतानि भवन्ति तानि सर्वाणि स्थूलभूतानि निवर्तन्ते, समाप्तिं गच्छन्ति, अर्थात सूक्ष्मभूतानि तु विराजन्ते, अर्थात सूक्ष्मभूतानि यानि सन्ति तैः एव पुरुषस्य सिद्धिः भवति इति पूर्वम् उक्तमस्ति। पुरुषाणां सिद्धिः कथम्, आत्मनः सिद्धिः कथं भवेत्, यतो हि तत्र सूक्ष्मभूतानि विराजन्ते, अतएव सूक्ष्मभूतानि नियत रूपेण, निश्चित रूपेण तत्र भवन्ति, परन्तु स्थूलभूतानि प्रतिजन्मनि आगच्छन्ति गच्छन्ति, अतएव प्रतिजन्म शरीरं यद् भवति तत् भिन्नं भिन्नं भवति, अतएव यदि मनुष्य पुनः मानव रूपेणापि उत्पन्नः भवति तत्रापि तस्य रूपादिकं परिवर्तितं जायते, अथवा सः जीवः यदि पशु योनौ गच्छति, पक्षी योनौ गच्छति, तदा तस्य रूपं परिवर्तितं जायते, अतएव स्थूलभूतानि यानि सन्ति तानि यावत् जीवनमस्ति तावत् एव भवन्ति, परन्तु सूक्ष्मभूतानि, सांख्यदर्शनस्य सिद्धान्तोऽयं यत् सूक्ष्मभूतानि यानि सन्ति अर्थात् तन्मात्राणि यानि सन्ति तानि मृत्योः अनन्तरम् अपि पुरुषपार्श्वे भवन्त्येव, किन्तु स्थूलभूतानि नष्टानि भवन्ति, एषः विषयः एव अत्र प्रतिपादितः अस्ति। पश्यामः, सूक्ष्मा माता पितृजा सह, तेषां सह सूक्ष्मभूतैः सह मातृपितृजा मात्रा पित्रा च उत्पन्नाः प्रभूतैः पंचभूतैः सह त्रिधा विशेषासु, तत्र विशेष रूपेण विशेषता, तत्र तस्मिन् शरीरे विशेषता कथं भवेत्, तत्र शान्तः घोरः मूढः वा भवेत्, सत्त्वगुणः भवेत्, रजोगुणस्य प्राधान्यं भवेत् अथवा तमोगुणस्य प्राधान्यं भवेत्। पुनश्च अग्रे उक्तमस्ति सूक्ष्मास्तेषां नियतः, सूक्ष्मभूतानि यानि सन्ति अर्थात तन्मात्राणि यानि सन्ति तानि तु नियतानि, निश्चितानि सन्ति, यत् प्रतिपुरुषं ते पुनः आगच्छन्ति, परन्तु मात्रा पित्रा च यस्य शरीरस्य अवाप्तिः भवति, प्राप्तिः भवति, तत् शरीरं यदा समाप्तं जायते तदा एतानि स्थूलभूतानि निवर्तन्ते, तर्हि स्थूलभूतानाम् अवशेषः न स्थितो भवति, भवतु किञ्चित् कालपर्यन्तं तिष्ठति, इत्थं स्थूलभूतानि निवर्तन्ते, समाप्तानि जायन्ते। अग्रे भवामः, बहु किञ्चित् विशिष्टं नास्ति अत्र। पूर्वोत्पन्नमसक्तं नियतं महदानन्दं
महदादि सूक्ष्म पर्यन्तम संसरति निरुपभोगम भावैरधिवाचितं लिंगम पूर्वोत्पन्नम असक्तम न सक्तम असक्तम नियतम महदादि सूक्ष्म पर्यन्तम संसरति निरुपभोगम भावै अधिवाचितं लिंगम। अत्रस्ते यत् पूर्वोत्पन्नम असक्तम, असक्तम इत्यस्य अभिप्रायः अत्र अस्ति अप्रतिहत गत्या विद्यमानम्, अप्रतिहत रूपेण विद्यमानम्, प्रतिहत रूपेण न अपितु अप्रतिहत रूपेण। अर्थात इदं सर्वदैव निश्चयेन आगच्छति एव। पंच तन्मात्राणि यानि सन्ति तानि सर्वाणि पुनः शरीरे आगच्छन्त्येव। तर्हि पूर्वोत्पन्नम् असक्तम्, अन्यतम महदादि सूक्ष्म पर्यन्तम्, महदादि सूक्ष्म पर्यन्तम् महत् इत्यतः स्वीकृत्य सूक्ष्म पर्यन्तम्, सूक्ष्म पर्यन्तम् अर्थात सूक्ष्म तन्मात्रा पर्यन्तम्। वस्तुतः सूक्ष्म भूतानि अत्र सांख्ये 18 उक्तानि। वेदान्ते अस्माभिः दृष्टमस्ति यत् 17 तत्र विवेचितमस्ति, परन्तु अत्र 18 सन्ति। 18 कानि कानि? महत्, अहंकार, 11 इन्द्रियाणि, तर्हि 13 अभवत्। पंच सूक्ष्म भूतानि अर्थात तन्मात्रा, इत्थम् 18 सूक्ष्म भूतानि कथ्यन्ते। तत्र किन्तु तन्मात्राणामेव विशेष रूपेण उल्लेखः सूक्ष्म तन्मात्रा रूपेण, सूक्ष्म महाभूत रूपेण क्रियते। परन्तु सूक्ष्म भूतानि एतानि 18 अपि सन्ति। तर्हि पूर्वोत्पन्नमसक्तं नियतं महदादि सूक्ष्म पर्यन्तं, महत् इत्यादि सूक्ष्म पर्यन्तम् इदं तु निश्चितं भवति यत् पुरुषेण सह एतानि सूक्ष्म भूतानि, सूक्ष्म तत्वानि अर्थात 18 तत्वानि आगच्छन्त्येव। प्रकृति स्वयं न आगच्छति, प्रकृति भिन्ना, पुरुषः भिन्ना, परन्तु पुरुषेण सह प्रकृतितः उत्पन्नाः पदार्थाः पुरुषेण सह मिलन्ति। पुरुषेण तेषां मेलनमपि विचित्रमस्ति। पुरुषः चिन्तयतु यत् यथा वेदान्ते अस्ति तथैव अत्रापि भ्रमवशात् सः चिन्तयति नहि यत् अहं संयुक्तो अहं जातः, परन्तु सः संयुज्यते एतैः। अत एव सः संसारे बद्धः भवति। अस्यैव विवेचनं योग सूत्रस्य आरम्भे अस्ति। योगश्चित्तवृत्तिनिरोधः तत्र अस्ति तदा द्रष्टु स्वरूपे स्थानम्। द्रष्टा स्वरूपे अवस्थितो भवति, अर्थात स्वकीयं रूपं जानाति यत् अहम् एतद् रूप एतादृशः अस्मि, तादृशः नास्मि। अन्यत्र किं भवति? वृत्तिसारूप्यम्। इतरत्र अन्यत्र वृत्तिसारूप्यम्। यथा चित्तवृत्तिः भवति तथैव कार्यं वयं कुर्मः, तस्मिन् समये बद्धता भवति। स एव भावः अत्रापि। यतोहि साङ्ख्य
योग दर्शने समान तंत्री रूपेण स्तः, अतएव अत्रापि स एव भावः उच्यते यत् महदादि सूक्ष्म पर्यन्तानि यानि तत्त्वानि सन्ति तानि पुरुषे विराजमानानि भवन्ति, आत्मनि विराजमानानि भवन्ति। तर्हि संसरित निरुपभोगम भावै अधिवासितम लिंगम। निरुपभोगम, निरुपभोगम, उपभोगम बिना भावै अधिवासितम लिंगम संसरति। निरुपभोगम, उपभोगम बिना भावै, भावै अर्थात धर्मादि भाव, धर्म धर्म अधर्म इत्थम सुखम दुखम इत्यादि ये भावा सन्ति, तै भावै अधिवासितम, अधिवासितम अर्थात वासनामय युक्तम। एते धर्मा अस्माकं मध्ये भवन्ति, ते वासना रूपेण सन्ति, अतएव भावै अधिवासितम इत्थम लिंगम संसरति। लिंगमेव संसरति केन प्रकारेण? पंचमहाभूत माध्यमेन। इत्थम एतानि लिंगानि यानि सन्ति, तत्र लिंगानि इत्यस्य अभिप्रायः अष्टादश लिंगानि यानि सन्ति, अथवा सामान्य रूपेण अत्र चिन्तयतु यत् सूक्ष्म भूतानि यानि सन्ति, सूक्ष्म तन्मात्राणि यानि सन्ति, तानि अत्र निरुपभोगम उपभोगम बिना भावै अर्थात धर्मादि भावै वासना रूपेण एते विराजन्ते। कुत्र विराजन्ते? पुरुषे विराजन्ते। तर्हि इत्थम एते ये गुणाः सन्ति, ते अथवा एतानि तन्मात्राणि यानि सन्ति, तानि किं कुर्वन्ति? अस्य विवेचनम् अत्र प्राप्यते ४४ कारिकायाम्। अत्र अस्ति पूर्वोत्पन्नम्, पूर्वम् उत्पन्नम् अस्ति, असक्तम् अर्थात अप्रतिहत रूपेण विद्यमान, तत्र प्रतिहतता नास्ति, अर्थात व्यवधानं तत्र न भवति। लिंगेषु ये विषयाः विराजन्ते, ते तु अप्रतिहत गत्या विराजन्ते। पुनः नियतम्, एते निश्चितं सन्ति, निश्चित रूपेण तत्र विराजन्ते। कथं? महदादि सूक्ष्म पर्यन्तं, महत् तत्त्वतः स्वीकृत्य सूक्ष्म तन्मात्रा पर्यन्तम् एतानि सर्वाणि तत्त्वानि निश्चितानि सन्ति, पुनश्च अप्रतिहत गत्या एते पूर्वोत्पन्नत्वात् विराजन्ते। अर्थात यदा कोऽपि जीवः भवति, तस्मिन् जीवे एते अप्रतिहत गत्या विराजन्ते। अनन्तरं किं भवति? सः जीवः यः अस्ति, सः संसरति निरुपभोगम भावै अधिवासितं लिंगम। नहीं, लिंगम यदस्ति, लिंग तत्वानि यानि एतानि सन्ति, तानि निरुपभोगम, ते स्वयं उपभोगं न कुर्वन्ति। उपभोगस्य कर्ता तु पुरुषः भवति, परन्तु भावै अधिवासितं, भावै
विविधा भावाः ये सन्ति धर्मादि रूपेण ये भावाः भवन्ति तै अधिवासितं तै युक्तम् अर्थात वासना माध्यमेन युक्तं वासना माध्यमेन अर्थात संस्कार माध्यमेन तेषां धर्मादि संस्कारः भवति तर्हि धर्मादि रूपेण ये संस्कार रूपेण ये विषयाः अस्माकं हृदि भवन्ति ते तैः लिंगं संसरति लिंग शरीरमेव संसरति संसारे विराजमानं भवति तदनन्तरं पंचमहाभूतानाम् उत्पत्त्या ते शरीर धारणं कुर्वन्ति इत्थम् अत्र लिंग शरीरस्य विवेचनमस्ति केन प्रकारेण शरीरं कार्यं करोति अस्यापि विवेचनम् अत्र विराजते अस्तु अग्रे भवामः चित्रं यथाश्रयमृते स्थाण्वादिभ्यो विना यथा छाया तद्वद् विना विशेषैर्न तिष्ठति निराश्रयं लिंगम् चित्रं यथा आश्रयं ऋते अर्थात तद्विना चित्रं यथा आश्रयं विना न तिष्ठति तथैव स्थाण्वादिभ्यो विना यथा छाया तथैव स्थाण्वादिभ्यः विना छाया न तिष्ठति स्थाणु इति किम् पप्पू रामचन्द्र जी ठूट् स्यु भवति महोदय वृक्षः वृक्षस्य एकः भागः भवति सः स्थाणु भवति ठूट् वृक्ष ठूट् इति भवति अहं छात्रान् प्रति उक्तवान् महोदय नमो नमः स्थाणु इत्युक्ते ठूँठ वृक्षः शिवश्च शिवः अन्यः एकः शिवः स्थाणुवृक्षः कः सुबोध वृक्षः कीदृशः वृक्षः ठूँठ वृक्षः ठूँठ कीदृशः ठूँठ नीरसः वृक्षः वृक्षः केवलं न कीदृशः स्थिर वृक्षः नीरसः वृक्षः भवति मूलेन सह स्थिरः भवति तद् वृक्षः राजू वस्तुतः शाखादिरहितः वृक्षः यः भवति सः स्थाणुः कथ्यते ठूठ वृक्ष हिंदी भाषायां यदि वयं कथयामः केवलं लम्बायमानं तत्र विराजते तत्र शाखादयः न भवन्ति सः कथ्यते स्थाणुः इति द्वितीयः अर्थः भवद्भिः दत्तः यः शिवः शङ्करः अत एव स्थाणुं भज भवच्छिदे भवच्छिदे अर्थात संसारतः मुक्त्यर्थं भवान् स्थाणुं भज अर्थात ठूठ वृक्ष इत्यस्य सेवां न करोतु अपितु शिवस्य सेवां करोतु सैन्धवम् आनय तर्हि सैन्धवम् आनय यदि भोजन कालः अस्ति तर्हि सैन्धवम् आनय अर्थात लवणम् आनय परन्तु यदि गमन कालः अस्ति तदा सैन्धवम् आनय अर्थात घोटकम् आनय अश्वम् आनय तथैव स्थाणु शब्दः अत्र अस्ति स्थाणु अर्थात शाखा विहीनः वृक्षः नीस वृक्षः अपि कोऽपि उक्तवान् सत्यं तदपि अस्ति वस्तुतः एतत् नीयस् शब्दं श्रुत्वा
मम मनसि एका कथा आगता अस्ति, भवन्तः सर्वे प्रायः जानन्ति। यदा बाणभट्टः कादम्बर्याः लेखने आसीत्, तस्मिन् समये सः मृत्युशय्यायां पतितः। सः ज्ञातवान् यत् कादम्बरी मया पूर्णा न भविष्यति। तदा सः तस्य द्वौ पुत्रौ आस्ताम्, सः द्वावपि आहूतवान्। सः इदमेव उक्तवान्, अग्रे कोऽपि शुष्कः वृक्षः आसीत्, तं विषये सः पृष्टवान् यत् कथयतु सः वृक्षः कः अस्ति। यः वैयाकरणः आसीत्, सः उक्तवान् शुष्को वृक्षस्तिष्ठत्यग्रे। परन्तु अन्यः यः आसीत् सः साहित्यिकः आसीत्। सः उक्तवान् नीरसतरुरिह विलसति पुरतः। भावः स एव, शुष्कः वृक्षः तिष्ठति अग्रे, अस्यैव भावः अस्ति नीरसतरुरिह विलसति पुरतः। परन्तु अत्र नीरसस्य विवेचनमस्ति, परन्तु रसवत्ता अस्ति, सरसता अस्ति। अत एव बाणभट्टः तं पुत्रम् उक्तवान् यत् भवान् एव कादम्बरीं पूर्णं करोतु। अतएव कादम्बर्याः पूर्वभागः अस्ति बाणभट्टस्य, अपरः भागः यः अस्ति सः अस्ति तस्य पुत्रस्य किं नाम? पुलिन्दभट्टः। भूषणभट्ट। यत्र कुत्रापि भूषणभट्टः तस्य नाम आगच्छति, यत्र कुत्रापि पुलिन्दभट्टः इति आगच्छति। अस्तु, कोऽपि भवेत्। तर्हि परन्तु तेनापि बहु उत्कृष्टतया, यदि भवन्तः द्रक्ष्यन्ति कादम्बरीम्, उत्तरभागमपि बहु उत्कृष्टतया तत्र विवेचनम् अस्ति। तत्र शैली यथा बाणभट्टस्य शैली अस्ति, तथैव तेनापि प्रयत्नः कृतः अस्ति। अतएव तस्य वैशिष्ट्यम् अस्ति कादम्बरी। कादम्बरी रसभरे रसमस्त एव। तर्हि चित्रं यथाश्रय मृते स्थाणवादिभ्यो विना यथा छाया। यथा आश्रयं ऋते आश्रयं विना चित्रं न भवति, चित्रस्थापनम् अस्माभिः करणीयमस्ति। भवन्तः सर्वदैव मम पृष्ठभागे एकं चित्रं पश्यन्ति। प्रायः 5 मासेभ्यः अत्रैव अहम् उपविशामि। तत्र इदं चित्रं भित्तौ विराजमानं भवति। तर्हि तत्र भित्तिः यदि न स्यात् तदा चित्रमपि न अभविष्यत्। अतएव चित्रं यथा आश्रयं ऋते आश्रयं विना आधारं विना चित्रं न भवति, अथवा स्थाणवादिभ्यो विना यथा छाया, स्थाणु यदि न भवति तदा छाया अपि न भविष्यति। शुष्कवृक्षः यदि अस्ति तस्य छाया तु भवत्येव। भर्तृहरिणा एतस्मिन् विषये बहु उत्कृष्टतया उक्तमस्ति। छायेव मैत्री खल सज्जनानाम्। अहं श्लोकं न श्रावयामि, भवन्तः पठिष्यन्ति। चित्रं यथा स्थाणवादिभ्यो यथा छाया, विना स्थाणोः छाया न भविष्यति, तथैव तद्वद् विना विशेषैः न तिष्ठति निराश्रयं लिंगम। तद्वत् तथैव विना विशेषैः, विना विशेष गुणैः, अर्थात विना महाभूतैः। अस्माभिः दृष्टमस्ति अविशेषः अर्थात सूक्ष्म तन्मात्रा, अविशेषः अर्थात स्थूलभूतानि। तर्हि तद्वद् विना विशेषैः, विशेषैः विना
अर्थात स्थूल भूतानाम अभावेन तिष्ठति निराश्रयं लिंगम, लिंगम निराश्रयं तिष्ठति। लिंगस्यापि कल्पना कर्तुं न शक्यते। लिंगं भवतु अस्ति, न तु व्यापी अस्ति, यतोहि तल्लिंगं मृत्योः अनन्तरम् अपि पुरुषे विराजते। एतानि अष्टादश लिंगानि, एतानि सर्वाणि पुरुषे मृत्योः अनन्तरमपि, अर्थात अस्य शरीरस्य नाशानन्तरमपि एते सर्वे विराजन्ते इति पूर्वमपि उक्तमेव अस्ति। परन्तु एतानि लिंगानि यदि आश्रय रूपेण शरीरं न स्यात् तदा एतेषां भावस्य स्थितिः न भविष्यति। अर्थात स्थूल शरीरं यदा विराजते तत्रैव, अर्थात स्थूल भूतेषु यदा स्थूल भूतेभ्यः स्थूल शरीरम् अस्माकं विराजते तदा एव तत्र तन्मात्राण्यपि जायन्ते भवन्ति, पुनश्च अन्यानि अपि सूक्ष्म तत्त्वानि विराजन्ते। अत्र अस्ति किम्? अस्माकं स्थूल शरीरं यदस्ति, यत्र स्थूल महाभूतानि विराजन्ते, क्षिप्त्यप्तेजो मरुद्व्योम, तर्हि यदा स्थूल भूतानि अस्माकं शरीरे विराजन्ते तदा आश्रय रूपेण इदम् आश्रयं भवति। अयम् इदं शरीरम् अस्माकं सूक्ष्म भूतानां कृते आश्रय भूतानि भवन्ति। कथम् आश्रय भूतानि भवन्ति? यथा स्थाणोः विना छाया न भवति, अथवा यथा आश्रयं विना चित्रं न भवति। भित्तिः यदि न भवेत् तर्हि चित्रं तत्र स्थापितं न स्यात्। तथैव स्थूल शरीरं विना, स्थूल शरीरं केन प्रकारेण जायते? तत्र स्थूल भूतानि भवन्ति। तर्हि स्थूल शरीरं विना एतानि लिंगानि यानि सन्ति तानि लिंगानि अपि भवितुं नार्हन्ति। अस्य एतस्य ज्ञानार्थमेव अत्र लौकिकम् उदाहरणद्वयं दत्तमस्ति। एकम् उदाहरणमस्ति चित्रं यथाश्रयमृते, अद्वितीयं स्थाणुवादिभ्यो विना यथा छाया, तथैव विशेषै विना, अर्थात महाभूतै विना, अर्थात महाभूतेषु किं तत्त्वं भवति? शांत घोर मूढ़ इत्यादयः। अतएव विशेष शब्दस्य अयमपि अभिप्रायः भविष्यति। तर्हि तद्वद् विना विशेषै न तिष्ठति निराश्रयं लिंगम, निराश्रयं लिंगम न तिष्ठति। लिंगम लिंगम कथं कथ्यते? लीनम् अर्थं लीनतां गच्छन्ति अथवा चिन्ह रूपेण एते विराजन्ते। साक्षात् तेषां स्थितिः न भवति। अतएव एतानि तत्त्वानि लिंगरूपेण उच्यन्ते। यतोहि एतानि सर्वाणि लीयन्ते, महाभूतानि अपि लीयन्ते, परन्तु एतानि सर्वाणि लिंगानि इत्थमेव, यतोहि एतानि लीयन्ते। पंचतन्मात्रा, एकादश महाभूतानि, एकादश इंद्रियाणि च अहंकारे, अहंकारश्च महत्तत्वे, अमहत्तत्वं च प्रकृतौ लीयते। अतएव एतानि लिंगानि इति उच्यन्ते। अतएव चित्रं यथाश्रयमृते स्थाणवादिभ्यो विना यथा छाया तद्वत् विना विशेषै विना न तिष्ठति निराश्रयं लिंगम। निराश्रयम्, आश्रयरहितं
लिंगम तत्र न विराजते भवतु अद्य एतावदेव। यदि कोऽपि प्रश्नः स्यात्। जी आचार्याः नमो नमः। रामचल अत्र अत्र मम शंका जायते। माता पितृजः सह प्रभूतैः त्रिधा विशेषा स्युः। अग्रे सूक्ष्मः लिखितं वर्तते। अग्रे सूक्ष्मः लिखितं वर्तते। माता पितृजः अग्रे सूक्ष्मः लिखितं वर्तते। हरि ओम्। किं लिखितमस्ति श्लोके? हरि ओम्। यथा अस्ति 37 श्लोकाः, तस्मिन् लिखितमस्ति सूक्ष्मा माता पितृजः। हरि ओम्। जी गुरुजी। 39 कारिकायामस्ति सूक्ष्मा माता समीचीनं। पंचभूतैः मम अत्र जिज्ञासा वर्तते कि स्थूलभूतानां त्रैविध्यस्य अत्र वर्णनं करोति कि स्थूलभूतानां प्रकारत्रयं भवति, परन्तु अत्र सूक्ष्मः किमर्थं दत्तमस्ति? अस्मिन् श्लोके स्थूलभूतानां त्रैविध्यस्य 39 कारिकायां सूक्ष्मा माता पितृजा सूक्ष्मा माता पितृजा सह प्रभूतैः त्रिधा विशेषा स्युः। सूक्ष्म तन्मात्रा ये सन्ति ते माता पितृजा सह प्रभूतैः पंचभूतैः सह विशेषा स्युः। अर्थात भवान् पृच्छति यत् सूक्ष्मा इत्यस्य आवश्यकता अस्ति। अत्र स्थूलानां चर्चा तर्हि सूक्ष्मानां चर्चा किमर्थम्? सूक्ष्मानां तु चर्चा नास्ति। अत्र तु केवलं सूक्ष्मपदार्थस्यैव चर्चा अस्ति, पंचमहाभूतानां चर्चा अस्ति। तर्हि सूक्ष्मा 40 कारिकायां सम्भवतः अस्ति। वस्तुतः प्रतीयते यत् न अत्र 40 कारिकायां तु 39 मध्ये एव वर्तते आचार्याः। स्थूलभूतानां जी आमाम् अत्र शारीरिक माता पितृजा सह उत्पद्यते। तत्र सूक्ष्माः विराजन्ते इति अग्रे अपि अस्ति। तेषां सूक्ष्मरूपेण एते नियताः सन्ति, निश्चिताः सन्ति। निश्चयेन ते विराजन्ते। माता पितृजा निवर्तन्ते। माता ये पदार्थाः सन्ति, माता पितृजा मात्रा पित्रा च उत्पन्नाः ये पदार्थाः अर्थात् अस्माकं शरीरं तत् निवर्तते। परन्तु अत्र भवतः प्रश्नः अस्ति सूक्ष्म इति पूर्वं कथं, किमर्थम्? आमाम् अत्र स्थूलानां त्रिविध्यस्य वर्णनं वर्तते। शरीरस्य त्रिविधम् इति वर्णनं करोति अत्र। स्थूलानां त्रिप्रकारकं। तो त्रिप्रकारकं किं भवति? सूक्ष्म इत्यस्य आवश्यकता न तत्तु आचार्य शान्ताघोरामूढाश्च आचार्य ज्ञातं, तत् ज्ञातं कि सूक्ष्मस्य आवश्यकता वर्तते। आमामाम् अत्र सूक्ष्मानाम् आवश्यकता अस्ति, तत्तु ज्ञातम्। अत्र अस्ति कि सूक्ष्मः स्थायी नियता भवति, मातृपितृजा अस्थायी भवति, शरीरस्य नाशं भवति। परन्तु स्थूलभूतानां ये चर्चा वर्तते त्रिविधं कथं भविष्यति? त्रिविधं का अस्ति? त्रैविध्यं तत्र स्थूलभूते तो कः अस्ति? कथं स्थूलभूतेष्वेव त्रैविध्यं विराजते। सत्त्वरजस्तम
कर्मांसि यानि सन्ति तत्र स्थूलभूतेष्वेव सन्ति शान्ताः पुरा मूढाश्च इति रूपेण तत्र उक्तमस्ति। समीचीनं समीचीनं भवतु। अन्यः कोऽपि? आचार्यः एकः मम वर्तमानकाले यदा प्रसङ्गं चलति कोरोना कालं तर्हि अस्मिन् कारिकायां यदि भवद्भिः उक्तम् अत्र 1:40 कारिकायां तर्हि मम मनसि एकः प्रश्नः आगच्छति यथा किं भवति यथा कोरोना बहिर्भवति तर्हि सः निष्क्रियः भवति यदा अन्तः शरीरे प्रविशति तर्हि सः सक्रियः भवति अत्रापि अस्ति यदा सूक्ष्म शरीरम् अस्ति अस्माकं 18 तत्त्वानि मिलित्वा निर्मितं भवति सः बहिः एवं भवति बहिर्भवति निष्क्रियः भवति यदा शरीरं धारयति तर्हि सक्रियः भवति किं सत्यमस्ति? व्याख्या तु करणीया अस्ति व्याख्यां करोतु तस्य विवेचनं करोतु साम्प्रतिककाले इत्थं विवेचनं करणीयम्। मम मनसि झटति एव आगतम् इति चिन्तनं सम्यक् अस्ति। प्रणमामि प्रणमामि। प्रणमामि महोदय। किञ्चित् वक्तव्यमस्ति? न किञ्चित् न। मनः रमते न वा कारिकायां? बहु आनन्दः आगच्छति गुरुवा, आनन्दः आगच्छति गुरुवा बहु। नहीं मध्ये मध्ये अत्र बहु स्पष्टता यत्र कुत्रापि न प्रतीयते परन्तु ते तु विषयाः सन्ति तेषां विवेचनं यदस्ति तद्विषये वयं किं कर्तव्यं तथापि अग्रे अपि यत्र तत्र इत्थम् आगमिष्यति यत्र मनसि भावः भविष्यति कथा नमो नमः महोदय, अहं मधुलिका अस्मि। स्थाणुः छाया कथं यदि शाखारहित तथापि स्थाणु लम्बायमानः तु किं प्रयोजनं? तथैव न भवेत्। वृक्षस्य छाया यथा भविष्यति वयं अस्माकं शरीरस्य छाया भवति तु, किन्तु अत्र प्रयोजनं किम् अस्ति? शाखारहित वृक्षस्य छाया नहीं कोऽपि उदाहरणरूपेण अत्र अस्ति यत् स्थाणोः यथा छाया भवति तेनैव पुनश्च चित्रं यथा आश्रयरहितं न भवति तथैव लिङ्गशरीरं यदस्ति तत् पञ्चसमितं केवलम् उदाहरणरूपेण विशेष प्रयोजनं नास्ति। किमपि उदाहरणं सांख्यकारिका अवबोधने तु कष्टम् अनुभवामि, किन्तु प्रयासं करोमि। अहं मध्ये मध्ये प्रेषयामि चित्रं। आमां पश्यतु तत्र भवतु शान्तिपाठः आं महोदय, श्रीमन्तः राम अचल महोदयाः शान्तिपाठं कुर्वन्तु। हाँ करोमि महोदय। ॐ शून्यमदः शून्यमिदं शून्यात् शून्यमुदच्यते
शून्यस्य शून्यमादाय शून्यमेवावशिष्यते। ओम शांति शांति शांति। प्रणमामि गुरुवा। प्रणाम सर्वेभ्यः नमः। प्रणमामि महोदय। प्रणमामि। शून्य से चर्चा जाता एव अद्य। प्रणमामि महोदय। अध्याभ्यासेन वदामि। आम तत् जातम्। आम् आम् अद्य उद्घाटनम् अभवत् नूतनमन्त्रस्य अद्य उद्घाटनम् अभवत्। मम मनसि आसीत् कि अद्यस्य अभ्यासं करोमि साक्षात् एव। आम् अस्तु नमो नमः महोदय। नमो नमः महोदय। नमामि। नमो नमः। इदानीं कट् जातम्।